प्रिय दर्शकों नमस्कार। महाशिवरात्रि की ढेरों शुभकामनाएं। महाशिवरात्रि के दिन भगवान भूत भावन भोलेनाथ जी का रुद्राभिषेक संपूर्ण रुद्राष्टाध्यायी के मंत्रों से करें। आइए प्रस्तुत करते हैं संपूर्ण रुद्राष्टाध्यायी। ध्यानं ध्यायेन्नित्यं महेशं रजतगिरिनिभं चारुचन्द्रावतंसं रत्नाकल्पोज्ज्वलाङ्गं परश्मिगवराभीतिहस्तं प्रसन्नं पद्मासीनं समन्तातस्तुतममरगणैर्व्याघ्रकृत्यं वसानं विश्वाद्यं विश्ववन्द्यं निखिलवैहरं पञ्चवक्त्रं त्रिनेत्रं नमः पार्वतीपतये हर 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 महादेव। श्रीगणेशाय नमः। हरिः ॐ मा गणानां त्वा गणपतिगुं हवामहे प्रियाणां त्वा प्रियपतिगुं हवामहे निधीनां त्वा निधिपतिगुं हवामहे वसो मम आहमजानि गर्भधमा त्वमजासि गर्भधम्मा गायत्री त्रिष्टुभ्यगत्यानुष्टुप्पङ्क्त्या सह बृहत्तुष्णिहा ककुप्सूचिभिः शम्यन्तु त्वा द्विपदा चाश्च चतुष्पदा त्रिपदा चाश्च षट्पदाः विच्छन्दा चाश्च सच्छन्दाः सूचिभिः शम्यन्तु त्वा सहस्तोमाः सह छन्दस आवृतः सह प्रमारिखयः सप्तदैव्याः पूर्वे काम्पन्तामनुदृश्य धीरा अन्वाले विनेरथ्यो नरश्मिन्ना जज्जाग्रतो दूरमुदैति दैवं तदुषुप्तश तथैवैति दूरङ्गमञ्ज्योतिखाञ्ज्योतिरेकं तन्मे मनः शिवसङ्कल्पमस्तु येन कर्माण्यपसो मनीषिणो जज्ञे कृणवन्ति विदधे कुधीराः यदपूर्वं यक्षमन्तः प्रजानां तन्मे मनः शिवसङ्कल्पमस्तु यत्प्रज्ञानमुदचेतो धृतिश्च ज्योतिरन्तरमृतं प्रजासु यस्मान्नरिते किञ्चन कर्म क्रियते तन्मे मनः शिवसङ्कल्पमस्तु येनेदं भूतं भुवनं भविष्यत्परिगृहीतममृतेन सर्वं मा येन यज्ञस्तायते सप्तहोता तन्मे मनः शिवसङ्कल्पमस्तु यस्मिन् ऋचः सामजजो गुंखि यस्मिन् प्रतिष्ठिता रथनाभाविवाराः यस्मिन् चित्तगुं सर्वमोतं प्रजानां तन्मे मनः शिवसङ्कल्पमस्तु सुखारथिरश्वानिव जन्मनुख्यान्ये नीयते भीषुभिर्वाजिन इव चित्प्रतिष्ठं जदजिरञ्जविष्टं तन्मे मनः शिवसङ्कल्पमस्तु हरिः ॐ मा सहस्रशीर्षः पुरुषः सहस्राक्षः सहस्रपात् स्वभूमिगुं सर्वतः स्मृत्वा च तिष्ठदशाङ्गुलं मा पुरुष एवेदगुं सर्वं यद्भूतं यच्च भाव्यं मा उताविर्तत्वशेषानो यदन्येनातिरोहति एतावानस्य महिमा तु जायांश पुरुषः पादोश विश्वाभूतानि त्रिपादस्यामृतं दिवि त्रिपादूर्ध उदयत्पुरुषः पादोस्येहा भवतुनः ततो विक्रम विक्रामत्साशनानशने अभि ततो विराट जायत विराजो अधिपूरुषः स जातो अत्यरिचत पश्चात् भूमिमतो पुरः तस्माद्दिव्या सर्वभूतः संभृतं बृहदार्यं पशुस्ताचक्रे वायुव्यानारण्या ग्राम्या शजे तस्माद्दिव्या सर्वभूतरिचः शामानि जज्गिरे छन्दागुंसि जज्गिरे तस्माद्ययुस्तस्माद्दजायत तस्मात् स्वा अजायन्तजे केचोभयादतः गावो हजज्गिरे तस्माज्जाता अजावयः तं यज्ञं बर्हिः प्रोक्षन् पुरुषं जातमग्रदः तेन देवा अयजन्त साध्यारिकयशजे यत्पुरुषं यददुः गदिधा व्यकल्पयन्ना मुखं किमस्यासीत् किं बाहु किमुरुपादा उच्येते ब्राह्मणोऽस्य मुखमासीत् बाहुराजन्यः कृतः ऊरु तदस्य यद्वैश्यः पद्भ्यागुंशूद्रो अजायत चन्द्रमा मनसो जातचक्षुः सूर्यो अजायत श्रोत्राद्वायुश्च प्राणश्च मुखादग्निरजायत नाभ्या आसीदन्तरिक्षगुं श्रीष्णो द्यौः समवर्तत
पद्भ्यां भूमृदिशः श्रोत्रा तथा लोकान् अकल्पयन् यत्पुरुषेण हविषा देवा यज्ञमतन्वत वसन्तो शासीदाजङ्ग्रिग्महिद्मः सर्धभिः सप्तास्यासन् परिधयस्त्रिः सप्तसमिधः कृताः देवा यद्यन्तन्माना अबध्नन् पुरुषं पशुं यज्ञेन यज्ञमयजन्त देवास्तानि धर्माणि प्रथमान्यासन्न तेहनाकं महिमानः सचन्त यत्र पूर्वे साध्याः सन्ति देवाः अद्भ्यः संहृतः पृथिव्यैरसा च विश्वकर्मणः समवर्तताग्रे तस्य तुष्टा विदधद्रूपमेति तन्मर्तस्य नमग्रे वेदाहमेतं पुरुषं महान्तमादित्यवर्णं तमसः तमेव विदित्वाति मृत्युमेति नान्यः पन्था विद्यते यनाय प्रजापतिश्चरति गर्भे अन्तर्जायमानो बहुधा विजायते तस्य योनिं परिपश्यन्ति धीरा तस्मिन् हस्तस्तुर्भुवनानि विश्वा जो देवेभ्य आतपति जो देवानां पुरोहितः पूर्वो जो देवेभ्यो जातो नमो रुचाय ब्राह्मये रुचं ब्राह्मं जनयन्तो देवा अग्रे तदब्रुवन्न यस्त्वैवं ब्राह्मणो विद्यातस देवा अशन्वसे श्रीष्यते लक्ष्मीष्टपत्न्या वहोरात्रे पार्श्वे नक्षत्राणि रूपमश्विनौ व्यातं विष्णन्निखाण मुम्मयिखाण सर्वलोकं मयिखाण हरिः ओं मा आशुः शिशानो मृगभो न भीमो घना घनः क्षोभणशरखणीनां संक्रन्दनो निमिष एकवीरः शतपुंसेन अजयत्सागमिन्द्रः संक्रन्दनेन निमिषेण जिष्णुना जुत्कारेण दुशमनेन दिष्णुना तदिन्द्रेण जयत ततः ध्वंजुधो नरैकुंस्तेन विष्णा सैकुवस्तैः सनिखङ्गिभिर्वसे सकुंसष्टा सयुध इन्द्रो गणेन सकुंसोमपाबाहु सदृगधन्वा प्रतिहिताभिरस्ता बृहस्पते परिदेया रथेन रक्षोहामित्रा अपवादमानः प्रभञ्जन् सेनाः प्रमिळो युधान्वयन्नस्माकमेध्य विरारसानां बलविजयाय सवीरः प्रवीरः शत्वान् वाजीशामान् उग्रः अभिवीरो अभिषत्वा सहोजा जैत्रमिन्द्रतमातिष्ठगोवित गोत्रविदं गोविदं वज्रबाहुञ्जयन्तमज्रप्रमिणन्तमोजसा हिमपुंसजाता अनुवीरयध्वमिन्द्रपुंसखायो अनुशपुंरवध्वम् अभिगोत्राणि सहसा गाहमानो दयो वीरः शतमन्युरिन्द्रः दुष्यवनः पृतनाकाण्युद्योष्माकपुंसेन अवसुक्नेषु इन्द्र आसान्येता बृहस्पति दक्षिणाज्ञः पुरयेतु सोमः देवसेनानामविभञ्जतीनां जयन्तीनां मरुतो जन्त्वरम् इन्द्रस्य विष्णो वरुणस्य राज्ञा आदित्यानां मरुतागुंसर्दौग्रम् महामनसां भुवनच्यवानां घोषो देवानां जयतामुदस्तात् हरिखय भगवन्नायुधान्यस्तनां मामगानां मनागुंसि उद्रहन् वाजिनान्युदृथानां जयतां जन्तु घोखाः अस्माकमिन्द्रः समृते खुद्वजे हुष्माकञ्जा इघवस्ता जयन्तु अस्माकं वीरा उतरे भवन्तु स्मा उदेवा अवता हवेखु अमीकाञ्चितं प्रतिलोभयन्ति गृहाणाङ्गानुपे परेहि अभिप्रेहि निर्दहशोकैरन्धेना मित्रा तमसा सचन्ताम् अवशिष्टा परापद सर्वे ब्रह्म सगुंसिते गच्छान्मित्रान् कृपते स्वमामि खाङ्कञ्चनोक्षिकः प्रेता जयता नर इन्द्रो वः शर्म यच्छतु उग्रावः सन्तु बाहवो नाधिक्या यथा सत असौजासेना मरुतः परेखामभेदेन ओजसा स्पर्धमाना ताङ्गूहत तमसा प्रकृतेन यतामि अन्यो अन्यन्न जानन् यत्र बाणाः सम्पतन्ति कुमारा विशिखा इव तन्न इन्द्रो बृहस्पतिरदितिः शर्मजचतु विश्वाः शर्मजचतु मर्माणि ते वर्मणाच्चादयामि सोमस्वा राजामृतेनानुवस्ताम् उरोर्वरीयो वरुणस्ते कृणोतु जयन्तन्त्वानुदेवा मदन्तु ॐ मा बिभ्राट् बृहद्युतु सौम्यं मध्वायुर्दधद्यपता वविभूतं वातजूतो जो अभिरक्षतित्मना प्रजाः पुकोखपुरुधा विराजति उद्यञ्जात वेदसन्देवं वहन्ति केतवः विश्वाय सूर्यं
जेनापावकचक्षसा भुरण्यन्तञ्जना अनु त्वं वरुण पश्यसि दैव्यावतुर्जु आगतपुंरतेन सूर्यत्वचा मध्वाजपुंसमञ्जाते तं प्रकथायं वेन चित्रं देवानां तं प्रकथा पूर्वथा विश्वते मथा ज्येष्ठता तिम्बरहि कदगुसुविदं प्रतीचीनं वृजनन्दोहसे धुनिमा सुञ्जयन्तमनुया सुवर्धसे अयं वेन शोधयत्रिशर्वाज्योतिर्जरायुरजसोऽभिमाने इममपागुसङ्गमे सूर्यस्य सुषुन्नमिप्रामतिभिरिहन्ति चित्रं देवानामुदगादनीकं चक्षुर्मित्रस्य वर्णस्याग्नेः अप्राद्या वा पृथिवी अन्तरिक्षगुं सूर्य आत्मा जगतस्तसुखश आन इडाभिर्विदते सुषष्टि विश्वानरः सविता देव एतु अपि यथानुमानो मत्सथानो विश्वं जगद्भित्वे मनीखा जदद्यकच्चवर्तहन्नुदगा अभिसूर्य सर्वन्तदिन्द्रसेवसे रणिर्विश्वदर्शतो ज्योतिकृतसि सूर्य विश्वमाभासि रोचनम् तसूर्यस्य देवत्वं तन्महित्वं मध्याकटोर्वितदगुं सञ्जभार जदेदयुक्तहरितः सरस्ताद्रात्रे वासतनुते शिमस्मै तन्मित्रस्य वरुणस्याभिचक्षे सूर्यं रूपं कृणुते द्योरुपस्ते अनन्तमन्यतु सतसपाजः कृष्णमन्यधरितः सम्भरन्ति वर्मः असि सूर्यबलादित्यमः असि महस्ते सतो महिमापनसते देवमः असि वत्सूर्यस्रवसा महा असि सत्रा देवमः असि मह्ना देवानामसुर्यः पुरोहितो विभुज्योतिरदाभ्यम् श्रायन्त इव सूर्यं विश्वेदिन्द्रश्च वसूनि जाते जनमान ओजसा प्रतिभागन्यदीधिम अद्या देवा उदिता सूर्यस्य निरपुंहसः पिपीता निरवध्यात् तन्नो मित्रो वरुणो मामहन्तामदितिः सिन्धुः पृथिवी उत द्यौः आदृष्णेन रजसा वर्तमानो निवेशयन्नमृतं मर्त्यञ्च हिरण्ययेन सविता रतेन देवो जाति भुवनानि पश्यन् हरिः ॐ मा ॐ भूर्भुवः स्वः नमस्ते रुद्रमन्यवौतोदैकवे नमः बाहुभ्यामुदते नमः जाते रुद्रशिवा तनूरघोरा पापकाशिनी तया नस्तन्वा सन्तमया गिरिशन्ताभिचाकश्रीः जामिकुङ्गिरिसन्तहस्ते बिभ्रकस्तवे शिवाङ्गिर्कृतां कुरुमाहि पुंसीः पुरुखं जगत् शिवेन वचसा त्वा गिरिशाच्छा वदामसि जथा नः सर्वमिजगदश्मकुं सुमना अशत अध्यवोचदधिवक्ता प्रथमो दैव्योऽभिकक अहिश्च सर्वाञ्जं भयन् सर्वांश जातु धान्यो धराचिः पराशुव अशौजस्ताम्रो अरुणतपभ्रुः सुमङ्गलः जैजैनगुं रुद्रावितो दिक्षुश्रिताः सहस्रशो वैखामुहेण ईमहे अशौजो वस्त्रपतिनीलग्रीवो विलोहितः उदैनं गोपा अदृशन्नदृशन्नुदहार्जः सदिष्टो मृणयातिनः नमोऽस्तु नीलग्रीवाय सहस्राक्षाय मीढुके अतोजे असतत्वानो हन्तेभ्यो करन्नमः प्रमुञ्च धन्वनसमुभयो राज्ञोर्यामा जाशते हस्तैकवः पराता भगो वप विजयन् धनुः कपर्दिनो विशल्यो बाणवा उत अनेशन्नसया इकव आहुरस्य निखङ्गति जाते हेतिर्मेष्टमहस्ते बभूवते धनुः तयास्मान् विश्वतस्वमयक्ष्मया परिभुज परिते धन्वनो हेतिरस्मान् ऋणक्तु विश्वतः अथोज इकुदिस्तवारे अस्मन्निधेहितम् अवतत धनुष्वगुं सहस्राक्षसते खुदे निशीर्य शल्यानां मुखा शिवो नः सुमना भव नमस्त आयुधाय नाथताय दृष्टवे उभाभ्यामुदते नमो बाहुभ्यां तव धन्वने मानो महान्तमुतमानो अर्भकं मानुक्षन्तमुतमान उक्षितं मानो वधेः पितरं मोतमातरं मानः प्रियास्तन्वो रुद्ररीरिका मानस्तोके तनये मान आयुकिमानो गोकुमानो अश्वेखुरीरिका मानो वीरान् रुद्रभामिनो वधीरविक्मन्तः सदमित्वा हवामहे नमो हिरण्यबाहवे सेनान्ये दिशाञ्च पदये नमो नमो वृक्षेभ्यो हरिकेशेभ्यः पशूनां पदये नमो नमः सकपिञ्जराय तुकीमते पतीनां पदये नमो हरिकेशायोपवीतिने पुष्टानां पदये नमो नमो बभ्लुषाय व्याधिने नानां पदये नमो नमो भवस्य हेते जगतां पदये नमो नमो रुद्रायाततायिने रुद्राणां पदये नमो नमः सूताय हन्ते वनानां पदये नमो नमो
नमो रोहिताय सपदये वृक्षाणां पतये नमो नमो भुवन्तये वारिस्कृताय औषधीनां पतये नमो नमो मन्त्रिणे वाणिजाय कक्षाणां पतये नमो नम उचैर्घोखाय क्रन्दयते पतीनां पतये नमो नमः स्नायते आधावते शत्वनां पतये नमो नमः सहमानाय आव्याधिनीनां पतये नमो नमो निखङ्गिणे ककुभाय स्तेनानां पतये नमो नमो निचेरवे परिचरायारण्यानां पतये नमो नमः वञ्चते परिवञ्चते स्थायूनां पतये नमो नमो निखङ्गिणकृतिमते तस्कराणां पतये नमो नमः श्रीभ्यो जिघागुंसद्भ्यो मुषणतां पतये नमो नमो श्रीमद्भ्यो नक्तञ्चरद्भ्यो विकिन्तानां पतये नमः श्रीगिरे गिरिचराय कुलुञ्चानां पतये नमो नमः युग्मद्भ्यो धन्वाय विषवो नमो नमः आतन्वानेभ्यः प्रतिदधाने विषवो नमो नमः आयच्छद्भ्यो सद्विषवो नमो नमो विसृजद्भ्यो विद्युद्विषवो नमो नमः जागृद्विषवो नमो नमः शयानेभ्य आसीने विषवो नमो नमः शिषद्भ्यो धावद्विषवो नमो नमः सभाभ्यः सभापति विषवो नमो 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 नमः आव्याधिनेभ्यो विविध्यन्ति विषवो नमो नमः उगणाभिषेकुंहति विषवो नमो नमो गणेभ्यो गणपति विषवो नमो नमो व्रातेभ्यो व्रातपति विषवो नमो नमो वृक्षेभ्यो वृक्षपति विषवो नमो नमो विरूपेभ्यो विश्वरूपेभ्यो नमो नमः सेनाभ्यः सेनानि विषवो नमो नमो रथिभ्यो अरथे विषवो नमो नमः क्षत्रिभ्यः संगृहीत विषवो नमो नमो महद्भ्यो अर्वके विषवो नमः नमस्तक्षभ्यो रथकारे विषवो नमो नमः कुलालेभ्यः कर्माले विषवो नमो नमो निखादेभ्यः पुञ्जिष्टे विषवो नमो नमः स्वनेभ्यो मृगयो विषवो नमो नमः स्वपति विषवो नमो नमो भवाय च रुद्राय च नमः सर्वा च पशुपतये च नमो नीलग्रीवाय च श्रीकण्ठाय च नमः कपर्दिने च विप्तकेशाय च नमः सहस्राक्षाय च शतधन्वने च नमो गिरिशयाय च शिपिष्टाय च नमो मेरुष्टमाय च कुमते च नमो हृष्वाय च वामनाय च नमो बृहते च वर्हीयसे च नमो वृद्धाय च सवृद्धे च नमो ज्ञाय च प्रथमाय च नमः आशवे चाजिराय च नमः शीघ्राय च शिव्याय च नमः ऊर्म्याय च वस्वन्याय च नमो नादेयाय च दिव्याय च नमो ज्येष्ठाय च कनिष्ठाय च नमः पूर्वजाय च परजाय च नमो मध्यमाय च पगल्भाय च नमो जघन्याय च बुद्ध्याय च नमः शोभ्याय च पिशसर्जाय च नमो जाम्याय च क्षेम्याय च नमः श्लोक्याय च वस्वन्याय च नमो उर्वर्जाय च खल्याय च नमो वन्याय च कक्ष्याय च नमः श्रवाय च प्रतिश्रवाय च नमः आशुखेणाय च सुरथाय च नमः शूराय च वभेदिने च नमो विल्मिने च कवचिने च नमो वर्मिणे च वरूथिने च नमः श्रुताय च श्रुतसेनाय च नमो दुन्दुभ्याय च हनन्याय च नमो धृष्टमे च प्रवेशाय च नमो निखङ्गिणे च कुजमते च मस्तीक्षणे खवे च युधिने च नमः स्वायुधाय च सुधन्वने च नमः श्रुत्याय च पथ्याय च नमः काट्याय च नीप्याय च नमः कुल्याय च सरस्याय च नमो नादेयाय च वैशन्ताय च नमः कूप्याय च वट्याय च नमो वीर्ध्याय च तप्याय च नमो मेघ्याय च य च नमो वर्ख्याय च वर्ख्याय च नमो वात्याय च रेखम्याय च नमो वास्तव्याय च वासुपाय च नमः सोमाय च रुद्राय च नमस्ताम्राय च अरुणाय च नमः शङ्गवे च पशुपतये च नमो उग्राय च भीमाय च नमो ग्रेवधाय च दूरे वधाय च नमो हन्त्रे च हनीयसे च नमो वृक्षेभ्यो हरिकेशेभ्यो नमस्तारायो नमः सम्भवाय च मयो भवाय च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च नमः पार्जाय च वार्जाय च नमः प्रतरणाय चोत्तरणाय च नमः स्तीर्त्याय च कुल्याय च नमः सक्व्याय च फेन्याय च नमः सिकत्याय च प्रवाहजाय च नमः दिगुंशिलाय च क्षयणाय च नमः कपर्दिने च पुलस्तये च नमः इरण्याय च प्रपत्याय च नमो वेद्याय च गोष्ठ्याय च नमः स्तल्प्याय च गेहजाय च नमो हृदज्याय च निवेक्याय च नमः काट्याय च गहवरेष्ठाय च नमः सुखियाय च हरित्याय च नमः पागुंसव्याय च
रस्याय च नमो लोप्याय चोलप्याय च नमः ऊर्व्याय च सूर्व्याय च नमः पर्णाय च पर्णसदाय च नमः उद्गुर्माणाय च विघ्नते च नमः आकिदते च प्रकिदते च नमः इकुपद्यो धनुकृतशवो नमो नमो वः देवानां हृदयेभ्यो नमो विचिनकेभ्यो नमो विक्षिणकेभ्यो नमः आनिहतेभ्यः द्रापे अन्धसस्वते दरिद्रनीललोहित आसां प्रजानां मेघां वसूनां मा भीर्मारोन्मोचनः किञ्चना ममत कृताय तवसे कपर्दिने शयद्वीराय प्रभरामहे मतीः जथा शमसद्विपदे चतुपदे विश्वं पुष्टं ग्रामे अस्मिन्ननातुरं मा रुद्रशिवा तनूः शिवा विश्वाहा भेखजे शिवा रुद्रश भेखजे तयानो मृणजीवसे परिणो रुद्रसे हेतुर्विणक्तु परित्वेकसि दुर्मतिरघायो अवस्थिरामगोद्रतनुकुमि दुस्तोकाय तनयाय मृणोमि दुष्टमशिवतमशिवो नः सुमना भव परमे वृक्ष आयुधन्निधाय कृतिं वसान आचर पिनाकं बिभृतागहि विकृत विलोहित नमस्ते अस्तु भगवः जास्ते सहस्रपुंहेतयो नमस्मन्यव पन्तु ताः सहस्राणि सहस्रशो बाहवोस्तव हेतयः तासामीशानो भगवः पराचीना मुखाकृति असंख्याता सहस्राणि जे रुद्रादिभूम्यां मा तेकां सहस्रयोजने वधन्वानि तन्मसि अस्मिन् महत्कर्णवेन्तरिक्षे भवा अधीतेकां सहस्रयोजने वधन्वानि तन्मसि नीलग्रीवाः शितिकण्ठा दिवगुंरुता उपसृताः तेकां सहस्रयोजने वधन्वानि तन्मसि नीलग्रीवाः शितिकण्ठाः सर्वा अधः क्षमाचराः तेकां सहस्रयोजने वधन्वानि तन्मसि जे वृक्षे कुशपिञ्जरा नीलग्रीवा विलोहिताः तेकां सहस्रयोजने वधन्वानि तन्मसि जे भूतानामधिपतयो विशिखासः कपर्दिनः तेकां सहस्रयोजने वधन्वानि तन्मसि जे पथां पतिरष्ट ऐले वृता आयुरुधा तेकां सहस्रयोजने वधन्वानि तन्मसि जे तीर्थानि प्रचलन्ति शिखाहस्तानि खङ्गिणः तेकां सहस्रयोजने वधन्वानि तन्मसि जेन्ने खुपि विद्यन्ति पात्रे खुपिबतो जनान्ना तेकां सहस्रयोजने वधन्वानि तन्मसि जयेतावन्तश भूया पुंसशतिशो रुद्रावितस्थिरे तेकां सहस्रयोजने वधन्वानि तन्मसि नमोऽस्तु तेभ्यो जे दिविजेखां वर्गमिकवः तेभ्यो दश प्राचीर्दश दक्षिणा दश प्रतीचीर्दशोदीचीर्दशोर्ध्वाः तेभ्यो नमो अस्तु तेनो वन्तु तेनो मृणेन्तु तेजन्दिक्मो जशनो द्वेष्टितमेकाञ्जं मे दद्मः नमोऽस्तु तेभ्यो जेऽन्तरिक्षे जेखां वाद इकवः तेभ्यो दश प्राचीर्दश दक्षिणा दश प्रतीचीर्दशोदीचीर्दशोर्ध्वाः तेभ्यो नमो अस्तु तेनो वन्तु तेनो मृणेन्तु तेजन्दिक्मो जशनो द्वेष्टितमेकाञ्जं मे दद्मः नमोऽस्तु तेभ्यो जे पृथिव्यां रेखामन्नमिकवः तेभ्यो दश प्राचीर्दश दक्षिणा दश प्रतीचीर्दशोदीचीर्दशोर्ध्वाः तेभ्यो नमो अस्तु तेनो वन्तु तेनो मृणयन्तु तेजन्दिक्मो जशनो द्वेष्टितमेकाञ्जं मे दद्मः हरिः ओं मा वय पुंसोमकृते तव मनस्तनूकुबिभृतः प्रजावन्तः सचेमहि एखते रुद्रभागः सहस्राम्बिकया तञ्जुकस्वाहैखते रुद्रभाग आपुस्ते पशुः अवरुद्रमदीमह जवदेवं त्र्यम्बकं मा जथानो वससरथानः श्रेयसरथानो व्यवसाय यात भेखजमसि भेखजङ्गवेश्वाय पुरुखाय भेखजं मा सुखं मेख्याय मेख्यै त्र्यम्बकं जजामहे सुगन्धिं पुष्टिवर्धनं मा उर्वारुकमिव बन्धना मृत्योर्मुक्षीयमामृतात् त्र्यम्बकं जजामहे सुगन्धिं प्रतिवेदनं मा उर्वारुकमिव बन्धना द्वितीयोमुक्षीयमामुतः एतते रुद्रावसन्तेन परो मूजवतोतिः अवतत धन्वापि नाकावशः कृतिवासा अयगुंसन्नः शिवोतिः त्रायुखं जमदग्नेः कश्यपशत्रायुखं मा जद्देवे कुत्रायुखं तन्नोऽस्तु त्रायुखं मा शिवो नामा शिवदिशिते पिता नमस्ते अस्तु माहि पुंसीः निवर्तयाम्यायुखेनाद्याय प्रजननाय राय स्पोखाय सुप्रजास्त्वाय सुवीर्याय हरिः ओं मा उग्रश भीमशध्वान्तशधुनिश सा सहमाश्चाभ्युवाच विक्षिपः स्वाहा अग्निगुं हृदयेनासनिगुं हृदयाग्रेण पशुपतिं कृसहितेन भवं जग्ना सर्वं मतस्नाभ्यामीशानं मन्युना महादेवमन्तः पशव्येनो ग्रन्देवं मनुष्णा वसितनुः सिंहीनिकोशाभ्यां लोहितेन विद्रवंशवृतेन दुर्दण्डौवृतेनेन्द्रं प्रक्रीडेन मरुतो वनेन साध्यान् प्रमुदा भवस्य कण्ठगुंरुदशान्तः पार्श्व्यं महादेवस्य चक्रशर्वस्य वष्णु पशुपतेः पुरी तत्
लोमभ्यः स्वाहा लोमभ्यः स्वाहा तुचे स्वाहा लोहिताय स्वाहा मेतुभ्यः स्वाहा मागुंसेभ्यः स्वाहा स्नावभ्यः स्वाहा स्तभ्यः स्वाहा मजभ्यः स्वाहा रेतसे स्वाहा पायवे स्वाहा आयासाय स्वाहा प्रायासाय स्वाहा संजासाय स्वाहा वियासाय स्वाहोद्यासाय स्वाहा शुचे स्वाहा शोचते स्वाहा शोचमानाय स्वाहा शोकाय स्वाहा स्वाहा तप्यते स्वाहा तप्यमानाय स्वाहा तप्ताय स्वाहा घर्माय स्वाहा निष्कृत्ये स्वाहा प्रायश्चिते स्वाहा भेकजाय स्वाहा जमाय स्वाहान्तकाय स्वाहा मृतवे स्वाहा ब्रह्मणे स्वाहा ब्रह्महत्यायै स्वाहा विश्वेभ्यो देवेभ्यः स्वाहा द्यावा पृथिवीभ्यां स्वाहा हरि ओं मावाजस्य मे प्रसवस्य मे प्रयतिश्च मे प्रसिद्धिश्च मे धीतिश्च मे कृतुश्च मे स्वरश्च मे श्लोकश्च मे सर्वश्च मे श्रुतिश्च मे ज्योतिश्च मे सुश्च मे जज्ञेन कल्पन्ताम् प्राणश्च मे व्यानश्च मे व्यानश्च मे सुश्च मे स्थितं च आधीतं च मे वाक्ष मे मनश्च मे चक्षुष मे श्रोत्रं च मे दशश्च मे बलं च मे जज्ञेन कल्पन्ताम् ओजश्च मे सहश्च आत्मा च मे तनुश्च मे शर्म च मे वर्म च मेऽङ्गानि च मे स्थीनि च मे परोगुंखि च मे शरीराणि च आयुष्च मे जरा च मे जज्ञेन कल्पन्ताम् ज्येष्ठं च आधिपत्यं च मे मन्युश्च मे वामश्च मे मश्च मे भश्च मे जेमा च मे महिमा च मे वरिमा च मे प्रतिमा च मे वर्किमा च मे द्राघिमा च मे वृद्धं च मे वृद्धिश्च मे जज्ञेन कल्पन्ताम् सत्यं च मे श्रद्धा च मे जगच्च मे धनं च मे विश्वं च मे महश्च मे क्रीडा च मे मोदश्च मे जातं च मे जनिकमाणं च मे सूक्तं च मे सुकृतं च मे जज्ञेन कल्पन्ताम् हृतं च मे मृतं च मे यक्ष्मं च मे नामश्च मे जीवादुश्च मे दीर्घायुतं च मे नमित्रं च मे भयं च मे सुखं च मे शयनं च मे सुखा च मे सुधीरं च मे जज्ञेन कल्पन्ताम् जन्ता च मे धर्ता च मे क्षेमश्च मे धृतश्च मे विश्वं च मे महश्च मे संविच्च मे गात्रं च मे शोष्च मे प्रशुष्च मे शीलं च मे लयश्च मे जज्ञेन कल्पन्ताम् संच मे मयश्च मे प्रियञ्च मे नुकामश्च मे कामश्च मे सौमनसश्च मे भगश्च मे द्रविणं च मे भद्रं च मे श्रेयश्च मे वसीयश्च मे जसश्च मे जज्ञेन कल्पन्ताम् ऊर्ध्व च मे शून्यता च मे पयश्च मे रसश्च मे घृतं च मे मधुश्च मे शक्तिश्च मे शपीतिश्च मे कृषिश्च मे विषश्च मे चैत्रं च म औद्भिद्यं च मे जज्ञेन कल्पन्ताम् रैश्च मे रायश्च मे पुष्टं च मे पुष्टिश्च मे विहुच मे प्रहुच मे पूर्णं च मे पूर्णतरं च मे कुयवं च मे क्षितं च मे नं च मे शुच मे जज्ञेन कल्पन्ताम् वित्तं च मे वेद्यं च मे भूतं च मे पविकच्च मे शुगं च मे शुकत्यं च मे ऋद्धं च मे ऋदिश्च मे कृतं च मे कृप्तश्च मे मतिश्च मे सुमतिश्च मे जज्ञेन कल्पन्ताम् व्रीहश्च मे जवाश्च मे माकाश मे तिलाश मे मुद्गाश मे कल्वाश मे प्रियंगश मे नवश मे श्यामाकाश मे नीवाराश मे गोधूमाश मे मसूराश मे जज्ञेन कल्पन्ताम् अस्माच मे मृतिकाच मे गिरेश मे पर्वताश मे शकताश मे वनस्पतिश्च मे हिरण्यं च मे यश मे श्यामं च मे लोहं च मे शीशं च मे त्रिभुज मे जज्ञेन कल्पन्ताम् अग्निशम आपश मे वीरुधजम ओकदश मे कृष्णपच्याश मे ग्राम्याश मे वशवारण्याश मे वित्तं च मे वितिश मे भूतं च मे भूतिश मे जज्ञेन कल्पन्ताम् वसुच मे वसतिश मे कर्म च मे शक्तिश मे अर्थश मे हेमश्च मे त्याज मे गतिश मे जज्ञेन कल्पन्ताम् अग्निश मे इन्द्रश मे सोमश्च मे इन्द्रश मे सविता च मे इन्द्रश मे सरस्वती च मे इन्द्रश मे पूखा च मे इन्द्रश मे बृहस्पति च मे इन्द्रश मे जज्ञेन कल्पन्ताम् इन्द्रश मे वरुणश मे इन्द्रश मे धाता च मे इन्द्रश मे तुषा च मे इन्द्रश मे मरुतश मे इन्द्रश मे विश्वे च मे देवा इन्द्रश मे जज्ञेन कल्पन्ताम् दिवि च मे इन्द्रश मे अन्तरिक्षं च म इन्द्रश मे द्यौष मे इन्द्रश मे समाश मे इन्द्रश मे नक्षत्राणि च मे इन्द्रश मे दिशश मे इन्द्रश मे जज्ञेन कल्पन्ताम् अगुंसश मे रश्मिच मे दाभ्यश्च मे दीपतश्च उपागुंसश मे त्रजाम च मे ऐन्द्रवायश्च मे मैत्रावरुणश मे आश्विनश मे प्रतिप्रस्थानश मे शुक्रश मे मन्दी च मे जज्ञेन कल्पन्ताम् आग्रणयश मे वैश्वदेवश्च मे ध्रुवश्च मे वैश्वानरश्च मे ऐन्द्राग्नश्च मे महावैश्वदेवश्च मे मरुत्वतीया च मे निकेवल्यश्च मे सावित्रश्च मे स्वदश मे पात्नी वदश मे हार्योजनश्च मे जज्ञेन कल्पन्ताम् श्रुचश्च मे समसाश मे वायव्यानि च मे द्रोणकलशश्च मे ग्रावाणश्च मे दिग्वणे च मे पूतभृच्च आधमनीयश्च मे वेदिश मे बलहिश्च मे वभितश्च मे स्वगाकारश्च मे जज्ञेन कल्पन्ताम् मे घर्मश्च मे ऋकश्च मे सूर्यश्च मे प्राणश्च मे स्वमेधश्च मे पृथिवी च मे दितिश्च मे दितिश्च मे द्यौश्च मे अङ्गुलयः तक्वरयोदिश्च मे जज्ञेन कल्पन्ताम् मृदञ्च मे ऋतवश्च मे तपश्च मे संवत्सरश्च मे होराष्टे ऊर्वष्टे मे बृहद्रथन्तरे च मे जज्ञेन कल्पन्ताम्
एका च मे त्रिश च मे त्रिश च मे पञ्च च मे पञ्च च मे सप्त च मे सप्त च मे नव च मे एकादश च मे एकादश च मे त्रयोदश च मे त्रयोदश च मे पञ्चदश च मे पञ्चदश च मे सप्तदश च मे सप्तदश च मे नवदश च मे नवदश च मे एकविंशति च मे एकविंशति च मे त्रयोविंशति च मे त्रयोविंशति च मे पञ्चविंशति च मे पञ्चविंशति च मे सप्तविंशति च मे सप्तविंशति च मे नवविंशति च मे नवविंशति च मे एकत्रिंशति च मे एकत्रिंशच्च मे गुंसच मे जज्ञेन कल्पन्तां मा चतुर्दश मे ष्टौ च मे द्वादश च मे द्वादश च मे षोडश च मे विंशति च मे विंशति च मे चतुर्विंशति च मे चतुर्विंशति मे अष्टाविंशति मे अष्टाविंशति मे द्वात्रिंशति मे द्वात्रिंशति मे एकत्रिंशति मे एकत्रिंशति मे चत्वारिंशति मे चत्वारिंशति मे चतुश्चत्वारिंशति मे चतुश्चत्वारिंशति मे अष्टाचत्वारिंशति मे जज्ञेन कल्पन्तां त्रिविश्च मे त्रिवीच मे द्वितीयवाच मे द्वितीयौहि च मे पञ्चाविश मे पञ्चावि च मे त्रिवशश्च मे त्रिवसा च मे तृजवाच मे तृजौहि च मे जज्ञेन कल्पन्तां वाच मे पष्टौहि च मे उक्षा च मे वसा च मे ऋकवश्च मे वेह च मे नमाश मे धेनुश्च मे जज्ञेन कल्पन्तां वाजाय स्वाहा प्रसवाय स्वाहा पिजाय स्वाहा कृतवे स्वाहा वसवे स्वार्पतये स्वाहिने मुग्धाय स्वाहा मुग्धाय वैनुगुंसिनाय स्वाहा विनुगुंसिन आन्त्यायनाय स्वाहान्त्याय भौमनाय स्वाहा भुवनस्पतये स्वाहा प्रजापतये स्वाहा इयन्ते राण्मित्राय यन्तासि वनूर्जे त्वाविष्टे त्वा प्रजानां त्वाधिपत्याय आयुर्यज्ञेन कल्पतां प्राणो यज्ञेन कल्पतां चक्षुर्यज्ञेन कल्पतां गुंसोत्रं यज्ञेन कल्पतां यज्ञेन कल्पतां महात्मा यज्ञेन कल्पतां ब्रह्मा यज्ञेन कल्पतां ज्योतिर्यज्ञेन कल्पतां मूषर्यज्ञेन कल्पतां पृष्ठं यज्ञेन कल्पतां ज्यो यज्ञेन कल्पतां स्तोम च जजुषरिकसाम च बृहच्चरतन्तरन्तरदेवा अगन्मामृता भूम प्रजापतेः प्रजाभूम भेट स्वाहा हरिः ओं मारिचं वाचं प्रपदे मनोजजुः प्रपदे शाम प्राणं प्रपदे चक्षुः श्रोत्रं प्रपदे वागोजः सहौजो मयि प्राणापानौ जन्मे चित्रं चक्षुषो हृदय मनसो बाधित्रिणं यस्मै तदधातु सन्नो भवतु भुवनस्य जगतिः भूर्भुवः स्वः कया नक्षत्र आभुवदूते सदा वृतः सखा कया सुचिकया वृता कस्त्वा सत्यो मदा नाम गुंष्टो मसदन्दसः दृढाचिदारुदेवसु अभिकुणः सखीनाममिता जेत्रीणां शतं भवास्यूतिभिः कया त्वन्यवोत्या विपन्नसे विखन्ना कया स्तोत्रभ्य आभरन्द्रो विश्वस्य राजते शन्नो असुदिपदे शञ्चतुपदे शन्नो मित्रः संवरुणः शन्नो भवतुर्जमा सन्न इन्द्रो बृहस्पतिः शन्नो विष्णुरुक्रमः शन्नो वातः पवतागुं सन्नस्तपतु सूर्यः शन्नः कनिकृतद्देवः पर्जन्यो अविवर्खतु अहानिशं भवन्तु नः सगुं रात्रिः प्रतिधीयतां शन्न इन्द्राग्नि भवतामवोभिः शन्न इन्द्रावरुणानातहव्या शन्न इन्द्रापूखणा वाजसातौ शमिन्द्रा सोमा सुविताय शन्नो देवीरविष्टय आपो भवन्तु पीतये संयोरविस्रवन्तु नः श्योना पृथिवीनो भवानिक्षरा निवेशनी यच्छानः शर्म सप्रथाः आपो हिष्टामयो भुवस्तान ऊर्जे दधातनो महेरणाय चक्षुषे जो वः शिवतमोरसतस्य भाजयते हनः उषतीरिव मातरः तस्मा अरङ्गमामवोजसक्षयाय जिन्वत आपो जनयथा च नः द्यौः शान्तिरन्तरिक्षगुं शान्तिः पृथिवी शान्तिरापः शान्तिरोखदयः शान्तिः वनस्पतयः शान्तिर्विश्वे देवाः शान्तिर्ब्रह्म शान्तिः सर्वगुं शान्तिः शान्तिरेव शान्तिः श्यामा शान्तिरेधि दिते त्रिगुं हमाम्यत्रस्य मा चक्षुषा सर्वाणि भूतानि समीक्षन्तां मा मित्रस्य हं चक्षुषा सर्वाणि भूतानि समीक्षे मित्रस्य चक्षुषा समीक्षामहे दिते त्रिगुं हमाज्योक्ते सन्दृशेभ्यः संयोक्ते सन्दृशेभ्यः सम्मा नमस्ते हर्षे सोचिके नमस्ते अस्वचिके अन्यास्ते अस्मत्तपन्तु हेतयः को अस्मभिर्गुं शिवो भव नमस्ते अस्तु विद्युते नमस्ते स्तन इतमे नमस्ते भगवन्नस्तु यतः स्वः समीहसे यतो यतः समीहसे ततो नो अभयं कुरु शन्नः कुरु प्रजाभ्यो भयन्नः पशुभ्यः सुमित्रियान आप ओखदयः सन्तु दुर्मित्यास्तस्मै सन्तु जोष्मान् द्वेष्टिजं च वयं द्युक्मः तचक्षुर्देवहितं पुरस्तात् शुक्रमुचरत पश्येम सरदः सतं जीवेम सरदः सतुं शृणयाम सरदः सतं प्रब्रवाम सरदः सतं दीनाः सतं भूयश सरदः शतात् हरिः ओं स्वस्ति न इन्द्रो वृधस्रवाः स्वस्ति नः पूषा विश्ववेदाः स्वस्ति नस्तार्क्ष्यो अरिष्टनेमिः स्वस्ति नो बृहस्पतिर्दधातु
पयः पृथिव्यां पय ओषधि कुपयो दिव्यन्तरिक्षे पयोधाः वयस्वतीः हि प्रदिशः सन्तु हयम् विष्णोरराटमसि विष्णोः सप्तेस्तो विष्णोः शिवरसि विष्णु ध्रुवोऽसि वैष्णवमसि विष्णवे त्वा अग्निर्देवता वातो देवता सूर्यो देवता चन्द्रमा देवता वशवो देवता रुद्रा देवता द्वितीया देवता मरुतो देवता विश्वे देवा देवता बृहस्पतिर्देवता तेन्द्रो देवता वरुणो देवता ओम सद्यो जातं प्रपद्यामि सद्यो जाताय वै नमो नमः भवे भवेनाति भवे भवसुमां भवोद्धवाय नमः वामदेवाय नमो ज्येष्ठाय नमः श्रेष्ठाय नमो रुद्राय नमः कालाय नमः कलविकरणाय नमो बलविकरणाय नमो बलाय नमो बलप्रमथनाय नमः सर्वभूतदमनाय नमो मनोन्मनाय नमः अघोरेभ्यो दघोरेभ्यो घोरघोरतरेभ्यः सर्वेभ्यः सर्वशर्वेभ्यो नमस्ते अस्तु रुद्ररूपेभ्यः तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्रः प्रचोदयात् ईशानः सर्वविद्यानाम् ईश्वरः सर्वभूतानां ब्रह्माधिपतिर्ब्रह्मणोऽधिपतिर्ब्रह्मा शिवो मे अस्तु तथा शिवो सोम शिवो नाम शिष्वधिष्ठिते पिता नमस्ते अस्तु मामाहि पुंसीः निवर्तयाम्यायुखेनाद्याय प्रजननाय राय स्पोखाय सुप्रजास्वाय सुवीर्याय स्वानि देव सवितदुरितानि पराशुव जद्भतन्तन्न आशुव द्यौः शान्तिरन्तरिक्षं शान्तिः पृथिवी शान्तिरापः शान्तिरोषधयः शान्तिः वनस्पतयः शान्तिर्विश्वे देवाः शान्तिर्ब्रह्म शान्तिः सर्वगुं शान्तिः शान्तिरेव शान्तिः सामा शान्तिरेधि ओम सर्वेखां वा एकवेदानागुणसोजित्साम सर्वेखामिमे न मनुष्येना व्यखिञ्चति ओम शान्तिः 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 सुशान्तिर्भवतु सर्वारिष्टशान्तिर्भवतु अनेन कृतेन श्रीरुद्राभिषेककर्मणा श्रीभवानी शङ्करमहारुद्रः प्रीयतां न मम श्रीशाम्ब सदाशिवार्पणमस्तु। इसी प्रकार के वीडियो देखने के लिए चैनल को सब्सक्राइब करें एवं वीडियो की आगामी सूचना पाने के लिए बेल आइकन के बटन को दबाएं। वीडियो शेयर एवं लाइक भी करें। मिलते हैं अगले वीडियो में। हर हर महादेव।